सप्रेमभीतिकमलाकरपल्लवाभ्यां संवाहनेऽपि सपतिक्लममादधानौ कान्तानवास्मानसगोचरसौकुमार्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये नित्यानमद्विधिशिवाधिकिरीटकोटि प्रत्युप्तदीप्तनवरत्नमहाप्ररोहै नीराजनाविधिमुदारमुपाददानौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये लक्ष्मीमहीतदनुरूपनिजानुभावनीलादिदिव्यमहिषीकरपल्लवानाम् आरुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये विष्णोपदे परमयुत्युदितप्रशंसौ यो मध्व उत्स इति भोग्यतयाप्युपातौ भूयस्तदेति तव पाणितलप्रतिष्ठौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये पार्थाय तत्सदृशसारथिनात्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यमिहतौ करदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये मन्मूर्तिकालीयफणे विकटाटवीषु श्रीवेङ्कटाद्रि शिखरे शिरसि श्रुतीनां चित्तेऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये।